सकलशुभकार्यसिद्धिकी कार्यविजयप्राप्तिकी ॐ श्रीवीरभद्राष्टोत्तरशतनामावली रुद्रं रौद्रावतारं हुतवहनयनं चोद्वकेशं सदंश्रं व्योमाङ्गं भीमरूपं। किनि किनिरभसज्वालं मालावृताङ्गं भूतप्रेतादिनादं कनकमणिमहाखड्गपात्रे वहन्तं वन्दे लोकैकवीरं त्रिभुवनविनुतं त्यामलं वीरभद्रम् ॐ श्रीवीरभद्राष्टोत्तरशतनामावली ॐ वीरभद्राय नमः ॐ महासूराय नमः ॐ रौद्राय नमः ॐ रुद्रावतारकाय नमः ॐ श्यामाङ्गाय नमः ॐ बुग्रदंशाय नमः ॐ भीमनेत्राय नमः ॐ जितेन्द्रियाय नमः ॐ ॐ नमः ॐ भूतनादाय नमः ॐ खगहस्ताय नमः ॐ त्रिविक्रमाय नमः ॐ विश्वव्यापिने नमः ॐ विश्वनादाय नमः ॐ विष्णुचक्रविभञ्जनाय नमः ं भद्रकालीपतये नमः ॐ भद्राय नमः ॐ भद्राक्षाभरणान्विताय नमः ॐ भानुदन्तभिदे नमः ॐ बुग्राय नमः ॐ भगवते नमः ॐ भावगोचराय नमः ॐ चण्डमूर्तये नमः ं चतुर्बाहवे नमः ओं चतुराय नमः ॐ चन्द्रशेखराय नमः ॐ सत्यप्रतिज्ञाय नमः ॐ सर्वात्मने नमः ं सर्वसाक्षिणे नमः निरामयाय नमः ॐ निय नमः ं निदूतपापौगाय नमः ॐ निर्विकल्पाय नमः ॐ निरञ्जनाय नमः ॐ भारतीनासिकाच्छेदाय नमः ॐ भवरोगमहाविषजे नमः ॐ भक्तैकरक्षकाय नमः ॐ बलवते नमः ं भस्मोद्दूलितविग्रहाय नमः ओं दक्षारये नमः वों धर्ममूर्तये नमः ॐ दैत्यसङ्गभयङ्कराय नमः वं पात्रहस्ताय नमः वों पावकाक्षाय नमः वों मकान्तकाय नमः वों महातेजसे नमः ॐ पद्मजाक्षादिवन्दिताय नमः वं महाभयनिवारणाय नमः वों महावीरगणाध्यक्षाय नमः ॐ महाघोरन् नृसिंहजिते नमः वों निःश्वासमारुतोद्धूतकुलपर्वतसञ्चयाय नमः ॐ दन्तनिष्पेषनारावमुकरी कृतदिक्तटाय नमः ॐ पादसङ्घट्टनोद्भ्रान्तशेषशीर्षसहस्रकाय नमः ॐ कुण्डलमण्डिताय नमः ॐ शेषभूषाय नमः ॐ चर्मवाससे नमः ॐ चारुहस्तोज्वलतनवे नमः ॐ उपेन्द्रेन्द्रयमादीनां देवानामङ्गरक्षकाय नमः ॐ पट्टिसप्रासपरसुगदाज्यायुधशोभिताय नमः ॐ ब्रह्मादिदेवदुष्प्रेक्ष्य प्रभासुम्बत्किरीटद्रुते नमः ॐ कूष्माण्डग्रहवेतालमारीगणविभञ्जनाय नमः कोटि विराजिताय नमः ॐ शरनागतवैकुण्ठब्रह्मेन्द्रामरक्षकाय नमः ॐ मण्डलाय नमः ॐ सर्वदेवशिरोरत्नसंगृष्टमणिपादुकाय नमः ॐ कटकभूषिताय नमः ॐ वागतीताय नमः ॐ दक्षहराय नमः वों वह्निजिह्वानिकृन्तनाय नमः ॐ सहस्रबाहवे नमः ॐ सर्वज्ञाय नमः वों, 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 वों सच्चिदानन्दविग्रहाय नमः ॐ वयाह्वयाय नमः वों विरोचनाय नमः ॐ कारुण्याक्षाय नमः वों गणाध्यक्षाय नमः ओं गर्वितासुरदर्पहृते नमः वों सम्पत्कराय नमः वों सदानन्दाय नमः वों सर्वाभीष्टफलप्रदाय नमः ं नूपुरालङ्कृतपदाय नमः वों व्यालयज्ञोपवीतकाय नमः वों भगनेत्रहराय नमः वों दीर्घबाहवे नमः ओं बन्दविमोचकाय नमः वों तेजोमयाय नमः वों सकवचाय नमः वों भृगुश्यश्रुविलुम्पकाय नमः ॐ यज्ञपूरुषशीर्षज्ञाय नमः वों यज्ञारण्यधवानलाय नमः ॐ भक्तैकवत्सलाय नमः वों देवसुलभाय नमः ॐ शाश्वताय नमः ओं निधये नमः ओं सर्वसिद्धिकराय नमः वों दान्ताय नमः वं सकलागमशोभिताय नमः ॐ भुक्तिमुक्तिप्रदाय नमः ॐ देवाय नमः ॐ सर्वव्याधिनिवारकाय नमः ॐ अकालमृत्युसंहत्रे नमः ॐ कालमृत्युभयङ्कराय नमः ॐ ग्रहाकर्षणनिर्बन्धमारणोच्चाटनप्रियाय नमः ॐ परं तन्त्रविनिर्भेदाय नमः ॐ परमात्मने नमः वों परात्पराय नमः वों स्वमन्त्रयन्त्रतन्त्रौगपरिपालनतत्पराय नमः वों पूजकश्रेष्ठचित्तस्तवाञ्चा शीघ्रवरप्रदाय नमः